श्रीसूक्त अष्टोत्तरशतनामावळि। ॐ हिरण्यवर्णाय नमः। ॐ हरिण्ये नमः। ॐ सुवर्णस्रजाय नमः। ॐ रजतस्रजाय नमः। ॐ हिरण्मये नमः। ॐ अनपगामिन्यै नमः। ॐ अश्वपूर्वाय नमः। ॐ रथमध्याय नमः। ॐ हस्तिनादप्रबोधिन्यै नमः। ॐ श्रियै नमः। ॐ देव्यै नमः। ॐ हिरण्यप्राकाराय नमः। ॐ आर्द्राय नमः। ॐ ज्वलन्त्यै नमः। ॐ तृप्ताय नमः। ॐ तर्पयन्त्यै नमः। ॐ पद्मे स्थिताय नमः। ॐ पद्मवर्णाय नमः। ॐ चन्द्रां प्रभासाय नमः। ॐ यशसा ज्वलन्ते नमः। ॐ लोके श्रियै नमः। ॐ देवजुष्टाय नमः। ॐ उदाराय नमः। ॐ पद्मिन्यै नमः। ॐ आदित्यवर्णाय नमः। ॐ बिल्वाय नमः। ॐ कीर्तिप्रदाय नमः। ॐ वृद्धिप्रदाय नमः। ॐ गन्धद्वाराय नमः। ॐ दुराधर्षाय नमः। ॐ नित्यपुष्टाय नमः। ॐ करीषिण्यै नमः। ॐ सर्वभूतानामीश्वर्यै नमः। ॐ मनसः कामाय नमः। ॐ वाचा आकूत्यै नमः। ॐ सत्याय नमः। ॐ पशूनां रूपाय नमः। ॐ अन्नस्य यशसे नमः। ॐ मात्रे नमः। ॐ आर्द्रां पुष्करिण्यै नमः। ॐ पुष्ट्यै नमः। ॐ पिङ्गळाय नमः। ॐ पद्ममालिन्यै नमः। ॐ चन्द्रां हिरण्मयै नमः। ॐ आर्द्रां करिण्यै नमः। ॐ यष्ट्यै नमः। ॐ सुवर्णाय नमः। ॐ हेममालिन्यै नमः। ॐ सूर्यां हिरण्मयै नमः। ॐ आनन्दमात्रे नमः। ॐ कर्दममात्रे नमः। ॐ चिक्लितमात्रे नमः। ॐ श्रीदेव्यै नमः। ॐ पद्मासन्यै नमः। ॐ पद्मोरवे नमः। ॐ पद्माक्षे नमः। ॐ पद्मसम्भवाय नमः। ॐ अश्वदाय नमः। ॐ गोदाय नमः। ॐ धनदाय नमः। ॐ महाधन्ये नमः। ॐ पद्मप्रियाय नमः। ॐ पद्मिन्यै नमः। ॐ पद्महस्ताय नमः। ॐ पद्मालयाय नमः। ॐ पद्मदळायताक्षे नमः। ॐ विश्वप्रियाय नमः। ॐ विष्णुमनोनुकूलाय नमः। ॐ पद्मासनस्थाय नमः। ॐ विपुलकटितट्यै नमः। ॐ पद्मपत्रायताक्षे नमः। ॐ गम्भीरावर्तनाभ्ये नमः। ॐ स्तनभरणमिताय नमः। ॐ शुभ्रवस्त्रोत्तरीयाय नमः। ॐ हेमकुम्भ्यै स्नापिताय नमः। ॐ सर्वमाङ्गल्ययुक्ताय नमः। ॐ क्षीरसमुद्रराजतनयाय नमः। ॐ श्रीरङ्गधामेश्वर्यै नमः। ॐ दासीभूतसमस्तदेववनिताय नमः। ॐ लोकैकदीपाङ्कुराय नमः। ॐ श्रीमन्मन्दकटाक्षलब्धाय नमः। ॐ विभवद्ब्रह्मेन्द्रगङ्गाधराय नमः। ॐ त्रैलोक्यकुटुम्बिन्यै नमः। ॐ सरसिजाय नमः। ॐ मुकुन्दप्रियाय नमः। ॐ सिद्धलक्ष्मे नमः। ॐ मोक्षलक्ष्मे नमः। ॐ जयलक्ष्मे नमः। ॐ सरस्वत्यै नमः। ॐ श्रीलक्ष्मे नमः। ॐ वरलक्ष्मे नमः। ॐ वरमुद्रां वहन्त्यै नमः। ॐ अङ्कुशं वहन्त्यै नमः। ॐ पाशं वहन्त्यै नमः। ॐ अभीतिमुद्रां वहन्त्यै नमः। ॐ कमलासनस्थाय नमः। ॐ बालार्ककोटिप्रतिभाय नमः। ॐ त्रिनेत्राय नमः। ॐ आव्याय नमः। ॐ जगदीश्वर्यै नमः। ॐ सर्वमङ्गलमाङ्गल्ये नमः। ॐ शिवाय नमः। ॐ सर्वार्थसाधिकाय नमः। ॐ त्र्यम्बकाय नमः। ॐ नारायण्यै नमः। ॐ महादेव्यै नमः। ॐ विष्णुपत्न्यै नमः। ॐ लक्ष्म्यै नमः। इति श्रीसूक्त अष्टोत्तरशतनामावळी।